ॐ नमो भगवते वासुदेवाय। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यतोऽन्वयतातिरतच्चार्तेष्वभिघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मप्रोञ्चितकैतवोऽत्र परमो निर्मत्सराणां सदा वेद्यं वास्तवमत्र वस्तु शिवदं दावत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तक्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुधं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरककादर आजुहाव पुत्रेदि तन्मयतया तरवोऽभिनेदु तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेघम् अध्यात्मदीपमतिथितीर्षदां तमोदं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनमुपयामि गुरुमुनीनां। मूगं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः। ध्यानावस्थितगद्गदेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुसुरा असुरगणा देवाय तस्मै नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म वासदां पुरतो मम। भूतैर्महद्भिर्य इमा पुरो विभु निर्माय सेदे यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलङ्कृशेष भगवान् भजांसि मे। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेदवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः। अध षष्ठोऽध्यायः। श्रीशुक उवाच ततः प्राचेतसोऽसिघ्नन्यामनुमनीद स्वयंभुवा षष्ठीं सञ्जनयामास दुहितृपितृवत्सलाकां दशधर्माय कायेन्द्रोर्दिष्ट तृणवदत्तवान् भूताङ्गिरकृशाश्वेभ्यो द्वे द्वे ताक्षाय चापराकां नामधेयान्यमूषां त्वं सापत्यानां च मे शृणु यासां प्रसूतिप्रसवैर्लोका आपूरितास्त्रयः भानुर्लम्बा खगुञ्जामिर्विश्वासाद्या मरुत्वती वसुर्मुहुर्मुहूर्ता सङ्कल्प धर्मपत्न्यः सुधां शृणु भानोस्तु देवर्षभ इन्द्रसेनस्तदो नृप विद्योद आसीलम्बाय ततश्च स्तनयित्नवः ककुम्भः सङ्गडस्तस्य कीकडस्तनयो यतः भुवो दुर्गाणि जामेयः स्वर्गो नन्दिस्तदोऽभवत् विश्वे देवास्तु विश्वाय अप्रजांस्तान् प्रचक्षते साध्यो गणस्तु साध्याय अर्थसिद्धिस्तु तत्सुतः मरुत्वां सज्जयन्तश्च मरुत्वत्यां बभूवतुः जयन्तो वासुदेवं च उपेन्द्र इति यं विदुः मौहूर्तिका देवगणा मुहूर्तायाश्च जग्निरे ये फलं प्रयच्छन्ति भूतानां स्वस्वकालजं सङ्कल्पायाश्च सङ्कल्पः कामसङ्कल्पज स्मृतः वसवोष्टौ वसो पुत्रा तेषां नामानि नेमे शृणु द्रोणप्राणो ध्रुवोर्कोऽग्निर्दोषो वसुर्विभावसुः द्रोणस्याभिमदे पत्न्या हर्षशोकभयादयः प्राणस्योर्जस्वती भार्या सह आयुः पुरोजवः ध्रुवस्य भार्या धरिणी असूत विवधा पुराः अर्कस्य वासना भार्या पुत्रा तर्षादय स्मृताः अग्निर्भार्या वसोर्धारा पुत्रा द्रविणकादयः स्कन्दश्च कृत्तिका पुत्रा ये वशाकादयसस्ततः दोषस्य शर्वरी पुत्रः शिशुमारोहरे कलाः वसोराङ्गिरसी पुत्रो विश्वकर्मा कृधिपतिः तदो मनुश्चाक्षुक्षोऽभूत् विश्वे साध्यो मनोसुताः विभावः सोरसूतोषा
व्युष्टं रोषितमापदं पञ्चयामोदभूतानि येन जाग्रति कर्मसु सरूपासूदभूतस्य भार्या रुद्रांशकोडिशक रैवदोजो भवो भीमो वाम उग्रो वृषाकपिः अजैकपादहिर्बुद्धिर्यो बहुरूपो महानितिम् रुद्रस्य पार्षदाश्चान्ये घोराभूतविनायकाः प्रजापतेरङ्गिरसः स्वधा पत्नी प्रत्यूनधा अधर्वाङ्गिरसं वेदं पुत्रत्वे चाकरोत्सतीं कृशाश्वोर्चिषि भार्यायां धूम्रकेशमजीर्जनत् दिशणायां वेदशिरो देवलं वयुनं मनुं तार्क्ष्यस्य व्यनता क्रुद्रुः पदङ्गी यामिनीति च पदङ्ग्यसूदपदगान् यामिनी शलभानथां सुपर्णासूदगरुडं साक्षाद्यज्ञेशवाहनं सूर्यसूदमनुरूत कद्दूर्नागानकेकशः कृतिकादीनि नक्षत्रा नीदो पत्न्यस्तु भारत दक्षशापासोनपत्य तासु यक्ष्मग्रहार्दितः पुनः प्रसाद्यतं सोम कलालेभेक्षये ददाका शृणु नामानि लोकानां मातॄणां शङ्कराणि च अधः कश्यपपत्नीनां यत्प्रसूदमिदं जगत् अदितिर्दिदिद्धनुः काष्ठा अरिष्टा सुरसा इळा मुनिक्रोधवशाताम्रा सुरभिसरमातिमिः तिमेर्यादो गणा आसन् श्वापदा सरमासुदाः सुरभेर्महिषा गावो ये चान्ये द्विषफा नृपा ताम्रायाशेन गृध्रोद्या मुनेरप्सरसाङ्गणाका दन्तशूकादयः सर्पा राजन् क्रोधवशात्मजाका इळाया भूरुका सर्वे यादुदनाश्च सौरसाका अरिष्टायाश्च गन्धर्वाका काष्ठाया द्विषभेतराका सुधादानोरेकष्टि तेषां प्रादानिका शृणु द्विमूर्धा शम्बरोरिष्टो हयग्रीवो विभावसुः अयोमुखशङ्कुशिरा स्वर्भानुकपिलोरुणक पुलोमा वृषपर्वा च एकचक्रोऽनुतापनक धूम्रकेशो विरूपाक्षो विप्रचित्तिश्च दुर्जयक स्वर्भानो सुप्रभाकन्या मुवाक नमुचिक्किल वृषपर्वणस्तु शर्मिष्ठां ययातिर्नाकुशो बली वैश्वानरस्सुतायाश्च चतस्रश्चारुदर्शनाकाम् उपदानवीहयशिरा पुलोमा कालका तदा उपदानवीं हिरण्याक्षः क्रतुर्हयशिरां नृपां पुलोमां कालकां च द्वे वैश्वानः सरसुतेतुकः उपयेमेद भगवान् कश्यपो ब्रह्मचोदितः पौलोमा कालकेयाश्च दानवा युद्धशालिनः तयो षष्टिसहस्राणि यज्ञघ्नांस्तेऽपि दुःपिदा खन जखानः स्वर्गदो राजन् एक इन्द्रप्रियङ्करः विप्रचित्तिः सिंहिकायां शतं चैकमजीजनत् राहुज्येष्ठं केतुक्षदं गृहत्वं य उपागतः अदादश्रूयतां वंशो योदितेरनुपौर्वशः यत्र नारायणो देव स्वांशेनावदरद्विभुः विवस्वानर्यमा पूषा त्वष्टावः सविता भगः दादा विदादा वरुणो मित्रशक्र उरुक्रमः विवस्वदश्राद्धदेवं संज्ञासूयद वै मनुं मिथुनं च महाभागा यमं देवं यमीं तदा सैव भूत्वा दवरवा नासत्या सुषवे भुवि छायाशनैश्चरं लेभे सावर्णीं च मनुं तदः कन्यां च तपतीं या वै वव्रे संवरणं पदिम् आर्यं नो मातृगा पत्नी तयोश्चर्णयसुधाः यत्र वै मानुषी जातिर्ब्रह्मणा चोपकल्पिता पूषणापत्यपिष्टादो दग्नदन्दो भवत्पुरा योऽसौ दक्षाय कुपितं जघासववृदद्विजः तुष्टुर्दैत्यानुजा भार्या रजना नाम कन्यका सन्निवेशस्तयोर्जज्ञे विश्वरूपश्च वीर्यवान् तं विवव्रिरे सुरगणाः स्वश्रियं द्विजतामपि विमतेन परित्यक्ता गुरुणान् अग्निरसरेण यद् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे षष्ठोऽध्यायः नारायण अखिल गुरु भगवन् नमस्ते. थैंक यू.